अस्य श्री श्री सुब्रह्मण्य कवच स्तोत्र महामन्त्रस्य ब्रह्म ऋषिः अनुष्टुप् छन्दः श्री सुब्रह्मण्यो देवता। ॐ नम इति बीजं, भगवत इति शक्तिः, सुब्रह्मण्यायेति कीलकम्। श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। साम् अङ्गुष्ठाभ्यां नमः। सीं तर्जनीभ्यां नमः। सूं मध्यमाभ्यां नमः। सैं अनामिकाभ्यां नमः। सौं कनिष्ठिकाभ्यां।